त्वमग्ने रुद्रो असुरो महो दिवः त्वगुं शर्धो मारुतं वृक्षयीशिषे त्वं वातैररुणैर्यासि शङ्गयः त्वं पूषा विधतः पासि नुत्मना देवा देवेषु श्रयध्वं प्रथमा द्वितीयेषु श्रयध्वं द्वितीयास्तृतीयेषु श्रयध्वं तृतीयाश्चतुर्देषु श्रयध्वं चतुर्दा पञ्चमेषु श्रयध्वं पञ्चमा षष्ठेषु श्रयध्वं षष्ठा सप्तमेषु श्रयध्वं सप्तमा अष्टमेषु श्रयध्वम् अष्टमा नवमेषु श्रयध्वम् नवमा दशमेषु श्रयध्वम् दशमा एकादशेषु श्रयध्वम् एकादशा द्वादशेषु श्रयध्वम् द्वादशास्त्रयोदशेषु श्रयध्वम् त्रयोदशाश्चतुर्दशेषु श्रयध्वम् चतुर्दशा पञ्चदशेषु श्रयध्वम् पञ्चदशा षोडशेषु श्रयध्वम् षोडशा सप्तदशेषु श्रयध्वम् सप्तदशा अष्टादशेषु श्रयध्वम् अष्टादशा एकान्नविगुंसेषु श्रयध्वम् एकान्नविगुंशा विगुंसेषु श्रयध्वम् विगुंशा एकविगुंसेषु श्रयध्वम् एकविगुंशा द्वाविगुंसेषु श्रयध्वम् द्वाविगुंशास्त्रयो विगुंसेषु श्रयध्वम् त्रयो विगुंशाश्चतुर्विगुंसेषु श्रयध्वम् चतुर्विगुंशा पञ्चविगुंसेषु श्रयध्वम् पञ्चविगुंशा षड्विगुंसेषु श्रयध्वम् षड्विगुंशा सप्तविगुंसेषु श्रयध्वम् सप्तविगुंशा अष्टाविगुंसेषु श्रयध्वम् अष्टाविगुंशा एकान्नत्रिगुंसेषु श्रयध्वम् एकान्नत्रिगुंशास्त्रिगुंसेषु श्रयध्वम् त्रिगुंशा एकत्रिगुंसेषु श्रयध्वम् एकत्रिगुंशा द्वात्रिगुंसेषु श्रयध्वम् द्वात्रिगुंशास्त्रयस्त्रिगुंसेषु श्रयध्वम् देवा आस्त्रिरेकादशास्त्रिस्त्रयस्त्रिगुंशाः उत्तरे भवता उत्तरवर्त्मान उत्तरसत्त्वानः यत्कामयिदं जुहोमि तन्मे समुज्झताम्। वयग्श्याम पतयोरयीणां भूर्भुवः स्वः स्वाहा। ॐ नमो भगवते रुद्राय। त्वमग्ने त्वमग्ने शतरुद्रीयमित्यस्त्राय फट्। भूर्भुवः सुवरोमिति दिग्बन्धः इति पञ्चमोऽन्यासः।